श्रीनारायणीयम् चतुर्दश दशकम् कपिलावतारम् समनुस्मृत तावत् कांग्रियुग्मः सम्मनुपङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनम् चरितं ते कथयन् सुखं निनाय समये खलु तद्र कर्दमाख्य द्रोहेण छाय भवस्तदीय वाचा द्रुतसर्गरसो निसर्गरम्यं भगवं स्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनोपुत्रीं दयितां न वापि पुत्री कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः सम्मनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्ट समागत्कर्दमागति प्रतीक्षम् मनुनोपाहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्याम् दृढशुश्रूषणय दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयेत कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपतेषु देवहूत्या शतवर्षमतव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानस मुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवासीत् निजभर्तृगिरभवन्निषेवा निरतया मतद्देवदेवहूत्या कपिलस्त्वमजायत जनानां प्रतयिष्यन् परमात्मतत्त्वविद्या वनमेयुषि कर्दमे प्रसन्ने मतः सर्वस्वमुपाधिशञ्जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति कपिलोपाख्यानं चतुर्दशदशकं समाप्तम्।